श्रीमद् रामायणे सुन्दरकाण्डे सप्तदशः सर्गः। ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामनवच्चन्द्रो हंसो नीलमिवोदकं साचिव्यमिव कुर्वन् स प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः शीतैः शिशेवे पवनात्मजं सददर्श ददः सीतां पूर्णचन्द्रनिभाननां शोकभारैरिव न्यस्तां भारैर्नावमिवाम्बसि दिदृक्षमाणो वैदेहीं हनुमान् पवनात्मजः सददर्शाविदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षीम् एककर्णां च कर्णप्रावरणां तथा अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकाम् अधिकायोत्तमाङ्गीं च तनुदीर्घशिरोधरां द्वत्सकेशीं तदा केशीं केशकम्बलधारिणीं लम्बकर्णललाटां च लम्बोदरपयोधरां लम्बोष्टीं चुबुकोष्टीं च लम्बास्यां लम्बजानुकां ह्रस्वां दीर्घां तदा कुब्जां विकटां वामना तथा करालां बुघ्नवक्त्रां च पिङ्गाक्षीं विकृताननां विकृताः पिङ्गलाः कालीः क्रोधनाः कलहप्रियाः कालाय समहाशूल कूढमुद्गरधारिणीः वराहमृगशार्दूल महिषाजशिवामुखीः गजोष्टहयपादिश्च निकादशिरसोपराः एकहस्तैकपादाश्च करकर्ण्यश्वकर्णिकाः गोकर्णैर्हस्तिकर्णिश्च हरिकर्णिस्तथा पराः अनासा अधिनाशाश्च तिर्यङ्नासा विनासिकाः गजसन्निभनाशाश्च ललोडोच्छ्वासनासिका हस्तिपादा महापादा गोपादा पादशूलिकाः अधिमात्रशिरोग्रीवा अधिमात्रकुशोदरीः अधिमात्रास्य नेत्राश्च दीर्घजिह्वानकास्तदा अजामुखीर्हस्तिमुखीः गोमुखी सूकरीमुखीः हयोष्टकरवक्त्रा च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ता च क्रोधनाः कलहप्रियाः कराला धूम्रकेशी च राक्षसीर्विकृताननाः पिबन्ति सततं पानं सदा मांससुराप्रियाः मांसशोणितदिग्धाङ्गीः मांसशोणितभोजनाः ताददर्श कपिश्रेष्ठो रोमहर्षणदर्शनाः स्कन्दवन्दमुपासीनाः परिवार्य वनस्पतिं तस्यादस्ता च तां देवीं राजपुत्रीम् अनिन्दितां लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजां क्षीणपुण्यां च्युतां भूमौ तारां निपतितामिव चारित्रव्यपदेशाढ्यां भद्रदर्शनदुर्गतां भूषणैरुत्तमैर्हीनां भद्रवात्सल्यभूषणां राक्षसाधिपसमृद्धां बन्धुभिश्च विनाकृतां वियूतां सिंहसमृद्धां बद्धां गजवधूमिव चन्द्ररेखां पयोदान्ते शारदा प्रैरिवावृतां क्लिष्टरूपाम् असंस्पर्शात् अयुक्तामिव वल्लकीं सीतां भद्रवशे युक्ताम् अयुक्तां राक्षसीवशे अशोकवनिका मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सक्रहामिव रोहिणीम्
ददर्श हनुमान् देवीं लताम् अकुसुमामिव सामलेन च दिग्दाङ्गी वपुषा चाप्यलङ्कृता मृणाली पङ्क्तिदिग्देव विभाति च मलिनेन च वस्त्रेण परिक्लिष्टेन भामिनीं संवृता मृगसावाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनाम् अधीनां भद्रतेजसा रक्षितां स्वेन शीलेन सीताम् असितलोचनां तां दृष्ट्वा हनुमान् सीतां मृगशाबनिवेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैः वृक्षान् पल्लवधारिणः सङ्गातमिव शोकानां दुःखस्योर्मि विमोदितां तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभिनीं प्रहर्षम् अतुलं लेभे मारुतिप्रेक्ष्य मैथिलीं हर्षजानि च सोऽश्रूणि तां दृष्ट्वा मदिरेक्षणां मुमोच हनुमांस्तत्र नमश्चक्रे च राघवं नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टो हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे सप्तदशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।